ओम श्री व्यंकटेशाय नमः। स्वतःचं घर, विवाह समस्या, संतती समस्या अशा सर्व समस्यांचं निवारण करणारं तसंच आपल्या सर्व मनोकामना पूर्ण करणारं श्री व्यंकटेश स्तोत्राचं व्रत। मद्यपान, मांसाहार टाळून, ब्रह्मचर्य पाळून स्त्री किंवा पुरुष कोणीही 3 सलग रात्री, रात्री 12 वाजता शुचिर्भूत होऊन स्नान करून श्री व्यंकटेश स्तोत्राची 21 आवर्तने पठन करावीत। नक्कीच आपल्या मनोकामना पूर्ण होतील। व्यंकटेशो वासुदेव प्रद्युम्नोमित विक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यंकटेशो वासुदेवः प्रद्युम्नोमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यंकटेशो वासुदेवः प्रद्युम्नोमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यंकटेशो वासुदेवः प्रद्युम्नोमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास। श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव। नारायण अधोक्षजः। श्रीधर पुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृतभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः। व्यङ्कटेशो वासुदेवः प्रद्युम्नोमितविक्रमः। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो व्यङ्कटाचलवासिनः। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः। गोविन्दो गोपतिः कृष्ण केशवो गरुडोध्वजः। वराहो वामनश्चैव नारायण अधोक्षजः। श्रीधरपुण्डरीकाक्षः सर्वदेवो स्तुतो हरिः। श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः। रमानाथो महाभर्ता मधुरः पुरुषोत्तमः। चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः। श्रीनिधिः सर्वभूतानां भयकृदभयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं। सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः। त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्यसंशयः। ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यं प्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्द त्यक्त्वा वैकुण्ठमुत्ततं स्वामी पुष्करिणीतीरे रमया सह मोदते। कल्याण अद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु। श्री स्वामी समर्थ महाराज की जय।